बालमोदिनी पञ्चमी कथा अचञ्चलं मनः। श्रीरामचन्द्रस्य वनवासकाले प्रवृत्ता घटना एषा। कदाचित् श्रीरामः केनचित् कारणेन कुटीरात् बहिः गतवान् आसीत्। लक्ष्मणः च वृक्षस्य अधः उपविश्य श्रीरामचिन्तने मग्नः आसीत्। तदा सीता भृशन्निद्रया आवृता जाता, परन्तु सा शिरस्थापयितुम् उपधानत्वेन न किमपि दृष्टवती। तदा ध्यानमग्नलक्ष्मणः तया अवलोकितः। तस्य अङ्के शिरस्थापयित्वा निद्राग्रस्ता सा शयितवती। किञ्चिदनन्तरं श्रीरामः तत्र आगतः। तत्रत्यं दृश्यं पश्यता रामेण अन्तर्ज्ञानेन वस्तुस्थितिः अवगता। यद्यपि श्रीरामः लक्ष्मणसीतयोः पावित्र्यविषये पूर्णतया जानाति स्म, तथापि तेन निश्चितं लक्ष्मणस्य परीक्षा करणीया इति। अतः सः शुकरूपं धृत्वा कञ्चित् वृक्षम् आरुह्य उपविश्य मनुष्यस्वरेण अवदत्। पुष्पं दृष्ट्वा फलं दृष्ट्वा दृष्ट्वा स्त्रीणां च यौवनं, त्रीणि रत्नानि दृष्ट्वा कस्य नोचलते मनः। एतत् श्रुत्वा जागरितः लक्ष्मणः अवगतवान् यत् अयं न कश्चन सामान्यः शुकः, किन्तु इन्द्रादिषु देवः कश्चन शुकरूपेण वदति इति। अतः सः प्रत्युत्तरितवान्, मनो धावति सर्वत्र मदोन्मत्तगजेन्द्रवत्, ज्ञानाङ्कुशे समुत्पन्ने तन्नो चलति मे मनः। एतेन वचनेन समाहितः अपि शुकदेहस्थ श्रीरामः पुनः अवदत्, अग्निकुण्डासमानारी घृतकुम्भसमो नरः, जानुस्थिता परस्त्री च कस्य नो चलते मनः। तदा लक्ष्मणः अपि झटिति पुनः अवदत्, पिता यस्य शुचिर्भूतो माता यस्य पतिव्रता, उभाभ्यां यश्च सम्भूतः तस्य नो चलते मनः। एतत् श्रुत्वा नितरां सन्तुष्टः श्रीरामः मूलरूपेण आविर्भूय लक्ष्मणाय आशीर्वचनानि प्रदत्तवान्।